गति मार्ग ज्ञातव्य लौकिक वैदिक प्रमाण ज्ञानाभावे तुमा परस्य सर्व प्रमाणात् दूरे वर्तमानस्य कदाचित् शक्तिवत् उपचलेन तत्रैव ज्ञायतीति आशंका दुरन्तवीर्यस्येति दृष्टान्तो यस्य वीर्यस्य पराक्रमो न समाप्यत एव कदाचिदपि समाप्ति चेत् प्रलयेति दुरन्तता प्रलयान्तरं तु ज्ञात्वा नास्तीति भावः किञ्च कालस्यैव परिज्ञानं सम्भवति तच्च कालचक्रं पाणो यस्य कालस्यापि स्थितिः तिष्ठति अथवा सर्वमेव जगद्रथः तस्यापि अधश्चक्रं तत्प्राणो यस्येति हस्तचालनेन चलति हस्ताधारस्य स कथं सकटस्थ ज्ञातुं शक्यते अथवा भगवद अनुवृत्तिरेव ज्ञान हेतु विद्या यो मायेति दीर्घकालात् अन्य नैरन्तर्यं च सेवायां माया अभावोऽपि अङ्ग्रम् सर्वै लौकिको वैदिकश्च माया भगवन्तं भजते एवं कृते अयम् अस्माभ्याम् इदं दास्यतीति बुद्ध्या भगवतः सकाशात् पदार्थान् ग्रहीतुं भगवद्वञ्चनार्थं प्रयत्नं करणार्थं भगवान् तु ततोऽपि चतुर ततो माया त्याज्य स्वयुक्ति विचारे मायेते पर्याय सन्तता निस्तरन्तर अनुपश्चाद्वृत्तिरिति च गति पश्चात् भावेन दीर्घकालादवो बोधितुं चरण परिज्ञानमि मार्ग ज्ञान हेतु तदेव पंकजं तस्य गन्धः भगवतः सैने पाद संवाने ऊर्ध्वमुखस्य चरणस्य अग्राणे गन्धो अनुभूयते तदा तेषां हृदये भगवान् स्वच्छन्द्रं सेते बहिरिन्द्रियाणि च गन्धेन आकुष्ठानि तथैव प्रविशन्ति स च भगवन् मार्ग जानाति इति ज्ञानपक्ष भक्तिपक्षे तु तस्य चरणो भक्तिमार्ग स च क्षुद्रे विशदे अन्तःकरणे आविर्भूतं सर्वजनं तदा गन्धसन्त प्रेम वा तस्य भजनं निरन्तरानुवृत्तिरिति एवं प्रासंगिकमुक्त्वा भिन्न उपक्रमेण प्रस्तुतमः अतेति प्रश्नेनैव ज्ञायते भवन्तो भगवन्निष्ठा इति यह संसारे भगवन्तो नम भवन्त यो यत् श्रद्धा स एव स इति वचनात् धन्या इति च धनं भगवद्भक्ति ज्ञानं अर्हन्ति इति धन्या इत्थमिति हीनमपि सम्बोध्य अनसौरम् अनवसरीकृत्य तन्मुखादपि परमादरणेन श्रवणम् एवं प्रकटः वासुदेवेति देवान्तर्भजनं निर्मितम् अखिललोकनाथेति च तस्य सर्व ईश्वरस्य च ज्ञात्वा वेदान्तवेद्यतां च एवं आत्मज्ञानार्थं सुदृढस्नेहार्थं च विशेषेण द्वयमुक्त्वा रुच्यार्थम् आत्मपदं प्रयुज्य भावां देवत्वेन रतिं कुर्वन्ति अतो धन्या इति कुर्वन्तमन्द तस्य फलं पुनः कालचक्र संसारचक्रे महावर्तरूपे पुनः पतनाभावः एतदेहावसानपर्यन्तं यथा भवतुं तथैव पुनः शब्दार्थः अनादरभावाय उग्रयते कुत्र इति उद्धृत्यमिति आकाङ्क्षम इदं भागवतमिति भगवता सर्वसम्बन्धी भागवतं नामेति वसितं पुरातनं पुराणमिति जातिशब्दः वेदेन समाङ्गितं मतान्तरेषु एव न तवेद विपत्तिषेद वस्तु निर्माणार्थं प्रासंगिकं कथमपि पुरुषोत्तमः कथेवैत्या उत्तमश्लोकचरित्रमिति उत्तमश्लोकस्य चरितं यत्र आशज्ञानेन भगवान् वेदव्यासो अभूयायाः ग्रन्थप्रवृत्ति सर्वां मुक्तये धनप्राप्ति कल्याणं च लक्ष्म्यात् सर्वगतायां भक्त्या श्रवणात् महदिति च स्वतो गुणतो अर्थतः च स्वतः ज्ञानार्थं परं ब्रह्मा व्यास शोकां वेदवत् पाठितवान् गोप्यत्वाच्च सूतमिति जितेन्द्रियत्वात् ज्ञानं च अत्र अंगम
तस उत्कृष्ट भागवतम फलमिति अभिप्रायेण आत्मवतामरमिति प्रमाणांतर चिंता न करते विद्या सर्ववेदेति तैवर्गिक नाम उद्धारार्थे वेद शिक्षुद्राणाम इत्यास उभयं सारोद्धारत्वात् सर्वोद्धारकत्वं परम्परामाश्रयेति स्पष्टं प्रायो मरणपर्यन्तम् अन्यनिवृत्ति गंगायामिति देशोत्कर्ष परमर्षिभिः सत्संग धर्म का शरणं गता इत्यदि षष्ठ प्रश्न उत्तरमान कष्ट धर्मस्तु भगवते सगत आस्थिते चरण शरण चिंता करे तो अंधकार तुल्यम् तेन पीहित दक्षिणां न त्वान्धानां स्वतो दुष्टानां अदुष्टानां पुनः धर्मादिज्ञापनार्थं पुराणरूपको अधुनोदित स्थितेव लोके प्रकृतिभूतेत्यर्थः सस प्राप्ति प्रकारमः तत्रेति विप्रायति संबोधनेन सर्वपुरकत्वा सुखप्रथमं पूरितवान् अधुना पुनः स्मरणेन भवन्तः पूरयन्ति इति लौकिकत्वभावाय ऋषिः असन्दिग्धार्थं कथनम् उत्तरत्रं प्रकाशनाय च भूरि तेजस प्रकाशय च ब्रह्मवित्वेन तेजो विशेषो वा सर्वज्ञत्वाय तथा सर्वतोमुखं भागवतं जातमित्या अहं च इति सर्व एव अधीतवन्तः अहं च तदोपदेशसभायां प्रसंगात् न श्रुतं किन्तु सुखानुग्रहात् उत्तः तत्र उपविश्य अनुग्रहं प्राप्य तत्र निविष्ट स अहम् उपदेशान् प्राप्त भागवतवान् युष्मान् च अध्ययनम् अनतिक्रम्य तन्मध्ये यथामति स्वबुद्ध्यानुसारेण अनेन गर्वपरिहार उक्ताद् अधिको अर्थो असाविति ज्ञायते इति भागवतश्रीनां श्रीलक्ष्मण भट्ट आत्मजं वल्लभचितायां प्रथम स्कन्धे तृतीयाध्याय सम्पूर्णम् चतुर्थाध्याय एवं भागवतार्थस्य निर्धारः स्वाधिकारत त्रिविकृतो द्वितीये तु त्रिवित्याज समर्थन मध्याधिकारी असाथं तदर्थ विनिरूप्यते नारदस्य अधिकारित्वात् सोऽतु चिन्ता करोतु तथाध्याये चतुर्थे तु व्यासचिन्ता निर्वृते उत्तम प्रक्रिया च वक्तुः हेतुर्निर्माणात् पूर्वप्रकरणेन स्वाधिकारानुसारेण शास्त्रार्थो निर्मितः प्रथमूलत्वेन च भागवतमुक्तम् अस्मिन् भागवते श्रुते श्रुतस्ययं शास्त्रार्थ प्रतिपाद तदेव अस्माभिरपि श्रोतव्यमिति अभिप्रायेण शौनकसुतं पृच्छतीत्याव्यासेति इति ब्रुवाणमिति सर्वत्र वक्तृत्ववाक्य च समाप्त्यन्तरं श्रोतुः प्रश्नः अनुत्कण्ठतया त्वय्या असावौ प्राप्तेव प्रश्न इत्याब्रुवाणमिति संभावना मात्रेण पुष्टे समूले शास्त्रार्थे निर्वृते वक्तरि महत्त्व श्रद्धया सम्यक् श्रोतं कृतवन्ते इत्याह संस्तुति संश्रवणं ग्रन्थावधि पूर्वमाकाङ्क्षायां प्राबल्य सर्वैव पुष्टम् अधुना किञ्चित् उत्कृष्टम् अस्ति इति बुद्ध्वा मननेनैव च निर्धारार्थं सहस्रसंवत्सरे च भगवदवतारनिश्चयात् तदर्थम् एव च सत्रारम्भकोलाहले सम्यक् श्रवणं न भविष्यति सर्वेषु शृण्वत्सुता सम्बन्धि देवता स्वरूपाभिज्ञ शौनक पृच्छति वृद्धो ज्ञानवृद्ध कुलस्य चतुश्रीकुलस्य प्रतिनियामकः बुद्धि निर्धारो ज्ञान वृद्धि भवति उतः प्रचारार्थं वचनं विश्वासः कुलाचार्य भवति वृद्ध कुलपति पद्वयेनाभिधम् चतुर्णाम् अत्र प्रश्न भागवत विषयक कर्तु विषयको वर्तु विषयक श्रोतु विषयकश्चेति तदवतममा सूत सूतेति आदरे विषय तव तो महाभाग्यं यद् भागवतं श्रुतवान् असीति महाभाग्येति संबोधनं न अस्माभ्यं न श्रोतु मात्र अस्मातु किञ्चित् अस्माभ्यं भागवतं देयमिति चतुर्थी वदतां मध्ये श्रेष्ठ निर्धारं न समास वदतां मध्ये त्वमेव श्रेष्ठः अस्यां कथायां श्रुतायां स्वयं शास्त्रतो निरूपिताम् एव कथां वदम् पुण्या धर्मरूपान् विहितत्वम् आद्य भागवतम्
श्रद्धा